ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु प्राग्वहतीयप्रकरणे अथवा ठगधिकारप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे तत्र वयं सर्वादौ विगतपाठे यत् सूत्रम् आरब्धं वस्नक्रयविक्रयाठन् तत्सूत्रविषये पठितवन्तः। तत्र क्रयविक्रयग्रहणं विगृहीतार्थम् इति अस्माभिः पठितं। तत्र क्रमशः क्रयविक्रयिकः नाम ठकि सति ठक् प्रत्यये सति क्रयविक्रयिकः क्रयिकः विक्रयिकः इति इमानि त्रीणि रूपाणि अस्माभिः साधितानि। ततश्च तत्र अग्रे सूत्रम् अस्माभिः पठितम् आयुधः छच इति। आयुध इत्यस्मात् शब्दात् छ इति प्रत्ययः अपि तत्र भवति, चात् ठन् अपि भवति इति तस्य अर्थः अस्माभिः दृष्टः। ततश्च तत्र हरत्युदङ्गादिभ्यः तत्र उत्सङ्गादिगणे पठितेभ्यः शब्देभ्यः तेन हरति इत्यस्मिन् अर्थे तत्र यथाविहितं प्रत्ययः भवति। उत्सङ्गेन हरति औत्सङ्गिकः इति च उदाहरणं तत्र अस्माभिः दृष्टम्। आयुधः छ इत्यस्य उदाहरणद्वयं। छ प्रत्ययपक्षे आयुधीयः, ठन् प्रत्ययपक्षे आयुधिकः इति रूपम् अपि दृष्टम्। ततः अस्माभिः सूत्रं पठितं भस्त्रादिभ्यष्ठन् इति। भस्त्रादिगणे पठितेभ्यः शब्देभ्यः ष्ठन् इति प्रत्ययः भवति। तेन हरति इत्यस्मिन् अर्थे। भस्त्रया हरति भस्त्रिकः इति पुल्लिङ्गे, स्त्रीलिङ्गे तावत् षित्वात् ङीषि सति भस्त्रिकी इति रूपं भवति इत्यपि अस्माभिः ज्ञातं। तदनन्तरं विभाषा विवधात् इति रूपम् इति सूत्रं पठितं। विवध इत्यस्मात् शब्दात् तेन हरति इत्यस्मिन् अर्थे विवधिकः इति रूपं भवति इति तत्र ज्ञातं। पक्षे ठगपि प्रत्ययो भवति, तेन वैवधिकः इति रूपमपि साधितं। तत्र विशिष्टः विचारः कः इति चेत् एकदेशविकृतन्यायद्वारा वीवधशब्दादपि ष्ठन् भवति। विवध इति शब्दात् तु भवत्येव, वीवधशब्दादपि भवति। अतः विवधिकः वीवधिकी इति रूपद्वयं तत्र अस्माभिः साधितं। ततः विवधशब्दस्य अर्थः अपि मूले एव यः उक्तः सः दृष्टः। नाम तत्र विवधवीवधशब्दौ उभयतः बद्धशिक्ये स्कन्धबाह्ये काष्ठे भवति इति तत्र ज्ञातं। ततः अण्कुटिलिकायाः इति सूत्रमपि अस्माभिः पठितं। तत्र कुटिलिका इति शब्दस्य अर्थः द्विधा दृष्टः। कुटिलिका नाम व्याधानां गतिविशेषः, अपि च लोहकारस्य कर्णभूतं सन्दंशादिकञ्च। तत्र कुटिलिकया हरति मृगान् अङ्गारकान् वा कौटिलिकः व्याधः अथवा कौटिलिकः कर्मारः इति रूपद्वयम् अर्थद्वये समानमेव रूपम् अर्थद्वये अस्माभिः तत्र साधितं। ततः तत्र अग्रिमं सूत्रम् अस्माभिः पठितं निवृत्ते क्षद्यूतादिभ्यः इति। तत्र अक्षद्यूतादिगणे पठितेभ्यः शब्देभ्यः तेन निवृत्तम् इत्यस्मिन् अर्थे तत्र ठक् इति प्रत्ययः भवति।
तेन तत्र अस्माभिः उदाहरणं साधितम् अक्षद्यूतेन निवृत्तम् आक्षद्यूतिकं वैरम् इति उदाहरणं तत्र साधितं। ततश्च त्रेर्मं नित्यम् इति सूत्रम् अस्माभिः आरब्धं वर्तते। अस्य च सूत्रस्य तत्र अर्थः अपि दृष्टः। सत्यं तत्र तेन निवृत्तम् इत्यस्मिन् अर्थे द्वितः क्त्रिः इति क्त्रिप्रत्ययान्तान् नित्यं मप्रत्ययः स्यादित्यर्थः इति तस्य अर्थः दृष्टः। अपि च उदाहरणानि तु द्रष्टव्यानि वर्तन्ते, परन्तु तत्र नाम समर्थानां प्रथमाद्वा इति महाविभाषायाः यद् अनुवर्तनं वर्तते तस्याः अत्र या प्राप्तिः भवति विभाषायाः महाविभाषायाः तस्याः निवृत्त्यर्थं नाम प्रकृतस्थले तस्याः निवृत्त्यर्थम् अत्र नित्यग्रहणं सूत्रे कृतं वर्तते। त्रेर्मं नित्यम् इति अस्माभिः पठितं। स च विषयः गतपाठस्य व्याख्यागतया अन्तिमया पङ्क्त्या अस्माभिः ज्ञातः। तत्र समर्थानां प्रथमाद्वा इति महाविकल्पनिवृत्त्यर्थं नित्यग्रहणम् इति तत्र यदुक्तं ततः अग्रे अस्माभिः इदानीं पठनीयं वर्तते। एवञ्च एषः पाठः तद्धितेषु प्राग्वहतीयप्रकरणस्य अथवा ठगधिकारप्रकरणस्य चतुर्थः पाठः सम्पन्नः। अधुना तावत् सम्पन्नः आसीत्। अधुना तावत् तत्र प्रकरणस्यास्य नाम प्राग्वहतीयप्रकरणस्यास्य अथवा ठगधिकारप्रकरणस्यास्य पञ्चमः पाठः आरब्धो भवति। तत्र व्याख्यात्रा अग्रे किमुच्यमानं वर्तते इति विषयम् आदाय वयम् अग्रे सरामः। कथयति ततश्च अस्मिन्नर्थे मप प्रत्ययं विना क्त्रिप्रत्ययान्तस्य प्रयोगः नेति भाष्ये स्थितं। नाम कुतः इदमुच्यमानं वर्तते? गतपङ्क्तिं पश्यन्तु, तया सम्बन्धः वर्तते। किम् उक्तं? समर्थानां प्रथमाद्वा इति महाविकल्पनिवृत्त्यर्थं नित्यग्रहणम् इति खलु उक्तम्। इत्येवं यदि उक्तं तर्हि नाम तत्र मप्रत्ययं विनैव क्तिप्रत्ययान्तस्य प्रयोगः न भवति। मप्रत्ययं विना कृतिप्रत्ययस्य प्रयोगः न भवति, नाम पक्षे वाक्यं न भवति। अस्माभिः इतः पूर्वं किं दृष्टं? पक्षे वाक्यमपि भवति, अपि च तद्धितान्तं रूपमपि भवति। यथा दशरथस्य अपत्यम् इत्यपि भवति, तद्धित प्रत्ययः अपि पक्षे भवति, दाशरथिः इय इति प्रत्ययः। अत्र तथा नास्ति। अत्र तु क्त्रिप्रत्ययान्तः यः शब्दः तस्य प्रयोगः मपु इति प्रत्ययं विना न सर्वथा भवति, सुतरां न भवति। अतएव तत्र उक्तं त्रेर्मं नित्यम् इति। कथयति एवञ्च अत्र अस्वपदविग्रहं दर्शयति। तर्हि अत्र यः विग्रहः लौकिकविग्रहः अत्र उच्यते सः अस्वपदविग्रहो भवति। स्वपदविग्रहः अस्वपदविग्रहः इत्यनयोः विग्रहयोः विषये च वयं जानीमः एव। अस्माभिः पूर्वं समासप्रकरणे विस्तरेण एतद्विग्रहद्वयस्य विषये पठितं वर्तते। एवं किल? तर्हि तत्र उच्यते नाम स्वपदविग्रहः नाम यत्र समस्यमानपदानि लौकिकविग्रहवाक्ये यथावत् श्रूयन्ते तेषां श्रवणं लौकिकविग्रहवाक्ये अपि भवति। सः विग्रहः स्वपदविग्रहः। समस्यमानपदानां लौकिकविग्रहवाक्यश्रवणं यत्र न भवति सः विग्रहः अस्वपदविग्रहः इति पुनः स्मारणं भवतु इति कृत्वा अत्र उक्तम्। समीचीनं।
तर्हि अग्रे तत्र उदाह्रियते, मूले पश्यन्तु, कृत्या निर्वृत्तं कृत्रिमम् इति। कृत्या यन्निर्वृत्तं भवति तत् कृत्रिमं भवति इति। तर्हि अत्र अयं विग्रहः यः वर्तते सः अस्वपदविग्रहः वर्तते, एवं किल। तर्हि रूपं किं साधनीयं? कृत्रिमम् इति साधनीयं वर्तते। पश्यन्तु, कृत्या निवृत्तम् इति उक्तं, कृत्र्या निवृत्तम् इति नोक्तं। नाम क्त्रि इति प्रत्ययान्तः शब्दः क्त्रि इति विग्रहेण स्वीकृतः। कुतः? तस्य मपं विना प्रयोगः एव न भवति। मप इति प्रत्ययः यस्य म इति अवशिष्यते, तं प्रत्ययं विना तस्य प्रयोगः एव न भवति। अतः सम्यक् तदेव कथयन्नस्ति अग्रे, अत्र विग्रहवाक्ये स्त्रियां तिन् इति तिन्नन्तोऽयं कृतिशब्दः। खलु न विग्रहवाक्ये तदेव कृत्या इति यद् श्रूयते खलु, कृति इति शब्दस्य स्त्रीलिङ्गे विद्यमानस्य तृतीयाविभक्तेः एकवचनान्तं तद्रूपं भवति। सः कृतिशब्दः तिन्नन्तः वर्तते इति स्पष्टता कृता। एषा स्पष्टता एतदर्थं कृता यत् क्त्रिप्रत्ययः मपं विना न प्रयोक्तुं शक्यते, अतः अत्र अस्वपदविग्रहः एव भवति इति। अत्र यद्यपि समासविषयः न, अत्र तद्धितविषयः अस्ति, परन्तु उभयविधोऽपि विग्रहः अत्रापि खलु सम्भवति, लौकिकविग्रहः अलौकिकविग्रहश्च। अग्रे कथयति, डुक्रियकरणे इति धातोः द्वितः क्त्रिः इति क्त्रिप्रत्ययान्तान् मपु इति। अग्रे कृत्सु अस्माभिः पठिष्यते इदं सूत्रं, डुक्रियकरणे द्वितः क्त्रिः इति। किमुच्यते तेन? द्वितः ये धातवः सन्ति, डुः इत् येषां, ते द्वितः। डुक्रियकरणे अपि तादृश एव धातुः वर्तते, द्वित् धातुः वर्तते। अस्य डु इत्यस्य तत्र इत् संज्ञा भवति। केन इति चेत् आदरीणि टु डवः, टु डवः। अस्तु, तर्हि कृ त्रि क्त्रि इति कित् वर्तते। कुतः कित्करणं तस्य? कुतः इति चेत् धातोः गुणनिषेधः यथा स्यात्, अन्यथा कृ इत्यत्र ऋवर्णः यः वर्तते तस्य गुणः स्यात् सार्वधातुकार्धातुकयोः। इगन्तम् अङ्गम् अस्ति अतः कृत्वा। तथा चेत् कर्त्री इति गुणयुक्तं रूपं स्यात्, कृत्रि इति न लभ्येत। अतः तस्य कित्करणं तद् विस्तरेण कृत्सु अपि पठिष्यते इत्युक्तमेव। अतः कृधातोः कृ प्रत्ययः तस्य त्रि अवशिष्यते, कृ त्रि। तदनन्तरं प्रकृतसूत्रं यदस्माभिः पठ्यमानं वर्तते, त्रेर्मं नित्यम्, एवं खलु। क्वचित् त्रेर्मं नित्यम् इत्यपि अस्ति, त्रेर्मं नित्यम् इत्यपि अस्ति इत्यपि उक्तमेव। सम्यक्। अतः प्रकृते नैव कृ त्रि म, तदनन्तरं सुप्रत्ययः अं पूर्वरूपं कृत्रिमम् इति रूपं सिद्धं भवति। समीचीनं। ततः तत्र उदाहरणान्तरं प्रस्तूयते, पक्त्रिमम् इति। तस्य लौकिकविग्रहं दर्शयति, पश्यन्तु। आम्, अपि च गतसूत्रस्य अर्थः ज्ञातः, गत उदाहरणस्य अर्थः ज्ञातः खलु। कृत्या निर्वृत्तं कृत्रिमम् इति। कृतिः नाम किम्?
डुक्रियकरणे इति धातोः भावे क्तिन् प्रत्ययः भवति। एवं खलु, भावार्थे क्तिन् प्रत्ययः भवति। कृतिः नाम कृधातोः यः अर्थः सः एव अर्थः कृतिः इत्यस्यापि भवति। सामान्येन वयं तस्य अर्थं स्वीकुर्मः खलु, रचना। कृतिः नाम रचना। ईश्वरस्य कृतिः सृष्टिः, अर्थात् ईश्वरस्य रचना सृष्टिः। तादृशः भावार्थापन्नः अर्थः अत्र स्वीकर्तव्यः। डुक्रियकरणे नाम कृतिः नाम करणम् इति वा वक्तव्यम्। तया कृत्या निर्वृत्तं यद्भवति तद् कृत्रिमं भवति इत्युच्यते। एवं खलु, नाम यत् वस्तुतः अवास्तविकम् इति अस्य अर्थः वयं लोके अपि अस्माभिः लोके अपि स्वीक्रियते। यद् वास्तविकं न भवति, केनापि कृतं भवति, निर्मितं भवति, तत् कृत्रिमम् इति उच्यते। समीचीनम्। आम्, एवं पक्त्रिमम् इत्यस्मिन् विषये कथयति। पक्त्या निर्वृत्तम् इति अश्वपदविग्रहः व्याख्याता कथयति। तत्र पचधातोः क्तिप्रत्ययः क्तिन् प्रत्यये सति पक्तिः इति रूपं भवति। क्तिन्नन्ताः शब्दाः स्त्रियामेव भवन्ति। एवं खलु, पक्त्या निर्वृत्तम् इति अश्वपदविग्रहो भवति। समीचीनम्। ततः तत्र डुपचष्पाके इत्यस्मात् त्रिप्रत्ययान्तान् मपु इति। डुपचष्पाके पचधातोः त्रिप्रत्ययः विधीयते। किं लभ्यते? पक्त्रि चकारस्य तत्र कुत्वादिकं विधाय ककारः लभ्यते। पक् त्रि, एवं किल। अतः पक्त्रि इति जायते। ततः मप् प्रत्ययः, त्रेर्मं नित्यम् इत्यनेन सूत्रेण क्षन्तव्यः, मप् प्रत्ययः भवति। पक्त्रि म अं पक्त्रिमम् इति रूपं तत्र सिद्धं भवति। पाकेन यत् सिद्धं भवति, यः सिद्धः भवति पदार्थविशेषः, तस्य कृते पक्त्रिमः अथवा पक्त्रिमम् इति वयं वक्तुं शक्नुमः। डुपचष्पाके इत्यस्मात् त्रिप्रत्ययान्तान् मप् इति अस्तु पठितम्। अग्रे अत्र वार्तिकमेकं वर्तते। किमुच्यते वार्तिकेन इति चेत्, पश्यन्तु, वार्तिकमेवमस्ति। भावप्रत्ययान्तादिमप् वक्तव्यः इति। कः अर्थः? भावप्रत्ययान्तात्, भावप्रत्ययः अन्ते अस्ति यस्य, तत् भावप्रत्ययान्तं, तस्मात् भावप्रत्ययान्तात्। समीचीनम्। इमप् वक्तव्यः। इमप् इति प्रथमाविभक्तेः एकवचनान्तं भवति। वक्तव्यः इत्यपि प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनम्। तत्र अग्रे उच्यते वार्तिकस्य अर्थपरतया कथयति व्याख्याता। पश्यन्तु, निवृत्तम् इत्यर्थे तृतीयान्तादिति शेषः इति। नाम निवृत्तम् इत्यस्मिन् अर्थे तृतीयान्तात् शब्दात्, तदपि कीदृशात्? भावप्रत्ययान्तात् इमप्, सूत्रेण तु मप् इति विहितः, एतेन इमप् इति प्रत्ययः वक्तव्यः इति। एवं खलु। तत्र कथयति, अत्र नित्यमिति न सम्बध्यते इत्यभिप्रेत्य लौकिकस्वपदविग्रहं दर्शयति। आम्, अस्मिन् वार्तिके नित्यमिति न सम्बध्यते, तत्तु मपः सन्दर्भे एव सम्बध्यते। किं? मप् इति। इमपः पक्षे तु न सम्बध्यते। एवं खलु। अतः
लौकिक तत्र विग्रहः स्वपदविग्रहः भवितुम् अर्हति। तदेव कथयति लौकिकस्वपदविग्रहं दर्शयति किं पाकेन निर्वृत्तम् इति। तत्र डुपचष्पाके इति धातुः खलु, तस्मात् इमप् प्रत्ययः पा पच् डुपचष् नाम पच् इति धातुः, पच् इति अवशिष्यते खलु। पच् इमप् एवं खलु। पच् इमप् इत्यवस्थायां तत्र सत्यं नैव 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 भावप्रत्ययान्तादित्युक्तं, क्षन्तव्यः भावप्रत्ययः आदौ आनयः खलु। सत्यं सत्यं। तर्हि प्रकृते पच धातोः आदौ भावप्रत्ययः आनयः कः? घञ्। पच धातोः अर्थः पाकः। भावे पाकः इति रूपं भवति। भावार्थकः प्रत्ययः तत्र घञ् भवति। सः अग्रे पठिष्यते एवं खलु। तर्हि का स्थितिः जायते? पच् घञ्, घञ् इति भावप्रत्ययः वर्तते, घञः अ अवशिष्यते। ततः चजोः कुघ्ण्यतोः इत्यनेन सूत्रेण तदपि सूत्रम् अग्रे एव पठ्येत। पच् इत्यत्र चकारस्य कुत्वं भवति। पक् अ अतुपधायाः इत्यनेन उपधः वृद्धिः भवति। पाक् अ पाक इति रूपं सिद्धं भवति। इदानीं भावप्रत्ययान्तता अस्य पाक इति शब्दस्य वर्तते इति कृत्वा एतस्मात् पाक इति शब्दात् इमपु इति प्रत्ययः भवति। इमपः इम इति अवशिष्यते। पाक इम। तदनन्तरं यस्य इति इत्यनेन ककारवर्तिनः अकारस्य लोपः भवति। ककारोत्तरवर्तिनः अकारस्य लोपः भवति। पाक इम पाकिम। तदनन्तरं सुप्रत्ययः तस्य स्थाने अं पाकिमम् इति रूपं सिद्धं भवति। एवं खलु। ततः त्यागिमम् इति अन्यदपि उदाहरणमेकं दत्तं वर्तते एवं खलु। पाकिमम् इत्यत्र विग्रहः कथं? पाकेन निर्वृत्तम् इति कृतमेव खलु। त्यागेन निर्वृत्तम् इत्यत्र त्यागिमम् इत्यत्र कथं विग्रहः? त्यागेन निर्वृत्तम् इति। पाकिमं नाम पाकद्वारा यत्सम्पन्नं, त्यागिमं नाम त्यागद्वारा अथवा त्यागकारणात् यल्लब्धं भवति, अथवा यद् निर्वृत्तं भवति। त्यागेन निर्वृत्तम् इति खलु अर्थः स्वीक्रियमाणः वर्तते। अतः तत्र त्यज इति धातोः तदेव पूर्वदेव घञ् प्रत्ययः भवति। भावे इत्यादीनि सूत्राणि घञ् प्रत्ययविधायकानि अग्रे पठिष्यन्ते इत्युक्तमेव कृतप्रकरणे। त्यज घञ्, घञः अ अवशिष्यते। त्यज अ ततः उपधः वृद्धिः अतुपधायाः इत्यनेन त्याज अ कुत्वं भवति। चयोः गण्यते इत्यनेन जकारस्य गकारः भवति। तत्र प्रक्रियया त्याग त्याग। इदानीं त्याग इत्यत्र घञ् प्रत्ययः अन्ते वर्तते। सः च भावप्रत्ययः वर्तते। अतः भावप्रत्ययान्तात् इमप् वक्तव्यः इत्यनेन वार्तिकेन। त्याग इम इत्यवस्थायां यस्येति चैत्यनेन गकारोत्तरवर्तिनः अकारस्य लोपः त्याग इम त्यागिम सुप्रत्ययः अम्पूर्वरूपं च विधाय त्यागिमम् इति रूपं तत्र भवति सिद्धम्। समीचीनम् इति एतावान् विशेषः अस्मिन् वार्तिके भवति। अग्रे अत्र सूत्रं वर्तते। तत् किमिति चेत् तद् इत्थम्। अपमित्ययाचिताभ्यां कक्कनौ इति। सूत्रे द्वे पदे स्तः। अपमित्ययाचिताभ्याम् इत्येकं पञ्चम्यन्तं पदं भवति।
कक्कनौ इति प्रथमाविभक्तेः द्विवचनान्तं पदं भवति। उभयत्रापि विग्रहः द्रष्टव्यः वर्तते। तत्र अपमित्य च, अपमित्येति अव्ययं वर्तते। कथम् अव्ययत्वं वर्तते? वक्ष्यते, ल्यबन्तं तद्भवति। अपमित्य च याचितश्च, अपमित्य याचितौ, ताभ्याम् अपमित्य याचिताभ्याम्, अत्र इतरेतरयोगद्वन्द्वसमासः भवति। ततः कक्च कञ्च कक्कनम्, एवं खलु। ततः तत्र सूत्रार्थः कर्तव्यः। तदर्थमत्र किं किम् अनुवर्तते तदपि द्रष्टव्यं। प्रकृते निर्वृत्तेक्षद्यूतादिभ्यः इत्यस्मात् सूत्रात् निर्वृत्ते इत्यनुवर्तते। तेन दीव्यतिखनिति चैतिचितम् इत्यस्मात् सूत्रात् तेन इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा यथासङ्ख्यं समर्थानां प्रथमाद्वा एते अत्र लभ्यन्ते। आम्, यथासङ्ख्यमनुदेशसमानाम् इत्यनया परिभाषया प्रथमात् अपमित्य इत्यस्मात् कक् इति प्रत्ययः भविष्यति। याचित इत्यस्मात् शब्दात् कन् इति प्रत्ययः अत्र विधेयः वर्तते। सम्यक्। तत्र सूत्रार्थं कथयिष्यति व्याख्याता अग्रे। ततः पूर्वं सूत्रस्य इतोपि सूक्ष्मतया ज्ञानाय अथवा सूत्रस्थान् विशेषान् कथयन्नस्ति व्याख्याता। किं कथयति चेत् मेङ् प्रणिदाने इत्यस्मात् धातुः वर्तते। मेङ् प्रणिदाने, तस्मात् धातोः विनिमयार्थकात्, नाम सः धातुः विनिमयार्थकः धातुः। प्रणिदानं नाम विनिमयः इति स्यात्। विनिमयार्थकात् उदीजाङाङो व्यतिहारे इति क्त्वा प्रत्यये, नाम तत्र अपमित्य इत्यस्य रूपस्य सिद्धिं कथयन्नस्ति। अप इति उपसर्गपूर्वकात् मेङः किम् अवशिष्यते? मे अवशिष्यते। ङकारस्य तु इति संज्ञा भवति। अप मे त्वा केन? उदीजाङाङो व्यतिहारे। सम्यक्। अप मे त्वा कथयति गतिसमासे, एवं खलु। कुगतिप्रादयः, अनेन गतिसमासो भवति। ल्यपि समासेन पूर्वेक्तो ल्यपु इत्यनेन क्त्वास्थाने ल्यप् भवति। का स्थितिः जाता? अप मे य। सम्यक्। अग्रे कथयति मयतेर्दन्यतरस्याम् इति एकं सूत्रं पठिष्यते अग्रे। तेन इत्वे, नाम मे इत्यत्र यः एकारः वर्तते तस्य इत्वं भवति। का स्थितिः जाता? अपमिय। अपमीय इत्यवस्थायाम् अग्रे प्रक्रियां दर्शयति। ह्रस्वस्य पितिकृतुक् इति तुगागमे इत्यनेन ह्रस्वस्य तुगागमः भवति। मि इत्यत्र इकारः यः अस्ति खलु तस्य तुगागमः भवति। तुकः त अवशिष्यते। मिदजोऽन्त्यात् परः इति परिभाषया अन्तावयवः सः भवति। का स्थितिः जायते? अप मि त् य। ततः अपमित्य इति अव्ययत्वं तस्य भवति। कुतः अव्ययत्वं केन सूत्रेण विधीयते तदपि अग्रे पठति। प्रथमपादस्य सूत्रं भवति त्वातोऽसुन् कसुनः इत्युक्तेरित्यर्थः। नाम तेन सूत्रेण अव्ययत्वं भवति इति। एवं खलु। ततः निर्वृत्तं नाम सूत्रस्य अर्थम् अधुना कथयन्नस्ति। अपमित्य इति शब्दं बोधयित्वा अर्थं कथयति। याचित् इति शब्दस्तु याचधातोः क्तान्तः भवितुम् अर्हत्येव। अतः तत्र बहुविशेषः नास्ति इति कृत्वा तत्र तद्विषये न उक्तवान्। सम्यक्। कथयति अग्रे निवृत्तम् इत्यर्थे अपमित्य
इति अव्ययात् प्रथमान्तात्। नाम अपमित्य इति यद् अव्ययं तस्मात् कीदृशात् प्रथमान्तात्। अग्रे उच्यते याचितशब्दाच्च तृतीयान्तात्। याचित इति शब्दः यः वर्तते तत् तृतीयान्तं स्वीकर्तव्यं तृतीयान्तात्। कक् कन् च नाम कक् कञ्च यथासङ्ख्यं स्याताम् इत्यर्थः। यथासङ्ख्यमनुदेशस्समानम् इति परिभाषाबलात् यथासङ्ख्यं प्रवृत्तिर्भवति इति। अतः तत्र सूत्रार्थः ज्ञातः। अग्रे किं कथयति तत् पश्यामः। अपमित्य इत्यंशे तृतीयान्तत्व असम्भवात् प्रथमान्तादिति लभ्यते। अपमित्य इति अव्यये तृतीयान्तत्वस्य सम्भवो नास्ति। तृतीयान्तः अर्थः तत्र न सम्भवति। कञ्चन अपि कारकम् आदाय तत्र तृतीयायाः उपपत्तिं वयं कर्तुं न शक्नुमः। सङ्गतिः नास्ति, सम्भवः तत्र नास्ति। अतः प्रथमान्तादित्येव तत्र उच्यते। यद्यपि अनुवृत्त्या अत्र प्रथमान्तार्थः न लभ्यते, प्रथमान्तात् इत्यर्थः न लभ्यते, तथापि समीचीनम्। उदाहरणं पश्यामः। उदाहरणविषये व्याख्यात्रा न उक्तं, तद् मूले अस्माभिः द्रष्टव्यं। किं कथयति अपमित्य निवृत्तम् आपमित्यकम् इति उदाहरणं दीयते। अपमित्य निर्वृत्तं नाम तत्र अस्य अर्थस्य सरलीकरणं कुर्वता तत्र नाम व्याख्यान्तरे केनचन व्याख्यात्रा उच्यते। किं नाम यदृणं यथा स्वीकृतं वर्तते तथैव तस्य प्रत्यर्पणम्। अर्थात् तत्र मेङ् प्रणिदाने इति धातुः दृष्टः खलु अस्माभिः अपमित्य इत्यत्र विनिमयार्थकात्। नाम विनिमयं कस्य ऋणरूपस्य। नाम यथा यदृणम् अस्माभिः स्वीकृतं, यथा नाम उदाहरणाय 100 रूप्यकाणि स्वीकृतानि, तर्हि यथा तानि स्वीकृतानि तथैव प्रत्यर्पितान्यपि। तद्वत् नाम तत्र वृद्धिं विधाय एवं खलु टेक्स् इति भवति खलु, करः, अथवा तत्र आधुनिकभाषायाम् इण्ट्रेस्ट् अथवा ब्याज् इति हिन्द्यां कथयन्ति खलु, तद् विनैव तथैव प्रत्यर्पितं। तद् आपमित्यकम् इत्युच्यते। तर्हि अपमित्य निवृत्तम् इति इति अव्ययात् प्रकृते कक् इति प्रत्ययः भवति। यथासङ्ख्यं खलु कक् इति। तर्हि अपमित्य कक्, कित्वात् आदिवृद्धिः, आपमित्य क, एवं खलु। आपमित्य क मेलनेन आपमित्य क इति जायते, ततः सुप्रत्ययः, तस्य अं पूर्वरूपम् आपमित्यकम् इति रूपं सिद्धं भवति। अग्रिमम् उदाहरणं पश्यन्तु। तस्मात् कन् भविष्यति। याचितेन निवृत्तं याचितकम् इति। एवं खलु। याचितेन नाम याचितः अथवा याचितं वस्तुविशेषं तेन निर्वृत्तं। निर्वृत्तं नाम तदेव सम्पादितम् इत्यादिषु अर्थेषु तत्र इत्यादि अर्थे तत्र सङ्गतिः कर्तुं शक्यते अर्थस्य। तद् याचितकं भवति। तत्र याचित इत्यस्मात् शब्दात् कन् इति प्रत्ययः। याचित कन्, याचित का मेलनं तावदेव। ततः सूतस्य स्थाने अं पूर्वरूपादिकं विधाय याचितकम्
याचितकमिति रूपं सिद्धं भवति। कित्करणे कक् इत्यत्र कित्करणे तु आदिवृद्धिः प्रयोजनं भवति। कन् इत्यत्र नित्करणे आदिवृद्धेरभावः स्वरे च विशेषः प्रयोजनं भवति। एवं खलु। ततः अत्र अग्रे अस्मिन् सूत्रे तु एतावानेव विशेषः वर्तते। अग्रे सूत्रमुच्यते। सूत्रं वर्तते एवं संसृष्टे इति। संसृष्टे इति सूत्रे एकमेव पदं वर्तते। संसृष्ट इति शब्दात् तत्र सप्तम्यां विभक्तौ संसृष्टे इति रूपं भवति। प्रकृतसूत्रं प्रति तेन दिव्यधिखनिति चैतिजितम् इत्यस्मात् सूत्रात् तेन इत्यनुवर्तते। औत्सर्गिकः ठक् प्राग्वहतेष्ठक् इति लभ्यमानः वर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा ये तत्सर्वमपि अत्र लभ्यते। समीचीनं। ततः सूत्रार्थः कर्तव्यः। मूले साक्षात् उदाहरणं दत्तं। व्याख्यात्रा सूत्रार्थमात्रं केवलमुक्तं। कथयति संसृष्टम् इत्यर्थे तृतीयान्तात् ठक् इत्यर्थः। एवं खलु। संसृष्टं नाम मिश्रितम्। उदाहरणैः तद् इतोपि विषयः स्फुटतां यास्यति। तत्र उच्यते दध्ना संसृष्टं दाधिकम् इति। दध्ना यद् मिश्रितं वर्तते यत्किमपि खाद्यं वा अथवा अन्नं वा अथवा अन्यत् किमपि तद् दाधिकं भवति। तर्हि तत्र दधि इति तृतीयान्तात् शब्दात् संसृष्टे इत्यनेन सूत्रेण अस्मिन् अर्थे तत्र ठक् प्रत्ययः औत्सर्गिकः विधेयः। संसृष्ट ठक् ठकः इकादेशः संसृष्टु क्षन्तव्यः दधि शब्दात् ठक् न तु संसृष्ट इत्यस्मात्। दधि ठक् दधि इका आदिवृद्धिः दाधि इका भसंज्ञत्वात् लोपः दाध् इक दाधिक सुप्रत्ययः सस्य रुत्वे विसर्गे सति दाधि नैव सुस्थाने अं पूर्वरूपे च सति दाधिकम् इति रूपं तत्र भवति सिद्धम्। सम्यक्। ततः अग्रिमं सूत्रम् अत्र पठ्यते। तच्च एवं चूर्णादिनिः। सूत्रे द्वे पदे स्तः चूर्णात् इति एकम् इनिः इति च अपरम्। चूर्णात् इति पञ्चम्यन्तं भवति इनिः इति प्रथमान्तं भवति। वयं जानीमः संसृष्टे इति यत् सूत्रं तस्य अत्र अनुवर्तनं भवति। तेन दिव्यति खनति चैतिजितम् इत्यस्मात् सूत्रात् तेन इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इमानि च सूत्राणि अत्र अनुवर्तन्ते। सूत्रार्थः द्रष्टव्यः। व्याख्यात्रा सूत्रार्थः उक्तः एवं कथं संसृष्टम् इत्यर्थे तृतीयान्तात् चूर्ण इति शब्दात् न अन्यत् अस्माभिः योजनीयं। चूर्ण इति शब्दात् इनिः इति प्रत्ययः भवति। एवं खलु। तर्हि चूर्ण इनि इनि इत्यस्य इन् अवशिष्यते। चूर्ण इन् भसंज्ञत्वात् णकारोत्तरवर्तिनः तत्र अकारस्य लोपः भवति। चूर्ण इन् चूर्णिन् चूर्णिन् इति शब्दः भवति। तस्य चूर्णी चूर्णिनौ चूर्णिनः इत्येवं रीत्या पुल्लिङ्गे रूपाणि भवन्ति।
तत्र चूर्णिनः अपूपाः इत्युच्यते। इति उदाह्रियते प्रथमाविभक्तेः बहुवचने। अपूपशब्दस्य बहुवचने अपूपाः इति भवति, खाद्यविशेषः। एवं खलु वयं जानीमः। ते नाम के, ते अपूपाः यदि चूर्णेन संसृष्टाः भवन्ति, मिश्रिताः भवन्ति चूर्णविशेषेण, चूर्णमपि नाम खाद्यचूर्णमेव, किमपि शर्कराचूर्णं वा भिन्नं चूर्णं वा, तर्हि ते चूर्णिनः अपूपाः इति अस्माभिः वक्तुं शक्यते। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रम् अधुना वयं पश्यामः। तच्च एवम्। लवणाल्लुकु इति। तत्र लवणात् इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। लुक् लुक् इति प्रथमाविभक्तेः एकवचनान्तं रूपं भवति। तत्र सूत्रस्य अर्थः यदि कर्तव्यः तर्हि अत्र द्रष्टव्यं किं किम् अनुवर्तते। संसृष्टे इति अनुवर्तते, तेन दीव्यति खनति चेति चितम् इत्यस्मात् तेन इत्यनुवर्तते, प्राग्वहते ष्ठक् इत्यस्मात् ठक् इत्यनुवर्तते, प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येतत् सर्वमपि अत्र अनुवर्तते। समीचीनं। ततः सूत्रार्थः कर्तव्यः। व्याख्याता किं कथयति, पूर्वसूत्रविहितस्य इति शेषः इति। नाम पूर्वसूत्रेण विहिताः याः इनिः तस्य नैव तेन न, संसृष्टे इत्यनेन विहितः यः औत्सर्गिकः ठक्, तस्य ठकः एतेन सूत्रेण लोपः। केन? लवणाल्लुक् इत्यनेन। यदि सः ठक् लवण इत्यस्मात् शब्दात् विहितः भवति तर्हि तत्र उदाह्रियते, किमुच्यते, लवणेन संसृष्टः लवणस्सूपः। यः सूपः लवणेन संसृष्टः अर्थात् मिश्रितः वर्तते, सः सूपः लवणः सूपः इत्येव। तत्र लवण इत्यस्मात् संसृष्टे इत्यनेन ठक् प्रत्ययः भवति। सम्यक्। अतः तत्र ठकः लवणाल्लुक् इत्यनेन लुक् भवति। अतः लावणिकः इति रूपं न भवति, लावणिकः सूपः इति रूपं न भवति, लवणः सूपः इति रूपं भवति। संसृष्टे इति अर्थः विवक्षितः भवति यदि तर्हि। भिन्नार्थे कदाचित् तदर्थसम्बद्धः प्रत्ययः नापि लुप्येत भवतु। अग्रे उदाहरणान्तरमपि प्रस्तौति। लवणं शाकं संसृष्टेन क्षन्तव्यः, लवणेन संसृष्टं यच्छाकं तच्छाकम् अपि लवणम् इत्येव भवति, न तु लावणिकं। कुतः? यतः संसृष्टे इत्यनेन यः औत्सर्गिकः ठक् विहितः तस्य ठकः अत्र लोपः भवति, लवणम् इत्येव अवशिष्यते। समीचीनम्। ततः अस्मिन् सूत्रे तावत् एतावानेव विशेषः वर्तते। अग्रे तत्र सूत्रान्तरं पठ्यते अधुना। तद्वर्तते एवं। मुद्गादण्, मुद्गात् इति प्रथमं पदं पञ्चम्यन्तं भवति, अण् इति प्रथमान्तं भवति। अत्र संसृष्टे इति सूत्रमनुवर्तते, तेन दीव्यति खनति चेति चितमित्यस्मात् सूत्रात् तेन इत्यनुवर्तते, प्रत्ययः परश्च तद्धिताः समर्थानां प्रथमाद्वा इतीमानि च सूत्राणि अत्र अनुवर्तन्ते। सम्यक्। तत्र
सूत्रार्थं कथयति व्याख्याता पश्यन्तु तेन संसृष्टम् इत्यर्थे तृतीयान्तादिति शेषः नाम तृतीयान्तात् मुद्गाद् इत्यनेन तत्र अण इति प्रत्ययः भवति ठकः अयम् अपवादः एवं खलु तत्र कथयति मौद्गः ओदनः इति उदाह्रियते मूले पश्यन्तु मौद्गः ओदनः कोऽर्थः मुद्गैः संसृष्टः अर्थात् मुद्गैः मिश्रितः संसृष्टः यः ओदनः सः मौद्गः भवति तर्हि मुद्ग इति शब्दात् अणप्रत्ययः आदिवृद्धिणित्वात् मौद्ग ततः गकारोत्तरवर्तिनः अकारस्य लोपः भवति मौद्ग ततः सुप्रत्ययः भवति तस्य ऋत्वं विसर्गश्च ओदनः इत्यस्य विशेषणत्वेन मौद्गः इति रूपं साधयामः एतावानेव विशेषः अस्मिन् सूत्रे वर्तते अग्रिमं सूत्रं व्यञ्जनैरुपसिक्ते इत्यस्ति तत्र व्यञ्जनैः इति तृतीयान्तं तृतीयाविभक्तेः एकवचनान्तम् उपसिक्ते तत्र उपसिक्ते इति सप्तम्यन्तं भवति प्रकृते तेन दीव्यति खनति चेति चितम् इत्यस्मात् तेन इत्यनुवर्तते अपि च औत्सर्गिकः ठक् अनुवर्तते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमात् वा एते च अत्र लभ्यन्ते ततः सूत्रार्थः व्याख्यात्रा उच्यमानः वर्तते किं कथयति पश्यन्तु उपसिक्तम् इत्यर्थे तृतीयान्तेभ्यः व्यञ्जनवाचिभ्यः ठक् स्यादित्यर्थः तेन उपसिक्तम् अधुना अर्थः परिवर्तितः एवं खलु उपसिक्तं नाम सेचनं विधाय कस्यचित् मृदुकरणं तद् उपसिक्तम् इति भवति संसृष्टं तु भिन्नं भवति तर्हि तत्र कथयति तत्र उपसेकशब्दस्य अर्थं कथयति नाम उपसिक्तम् इति क्तान्तम् उपसेक इति घयन्तम् अजन्तं वा अतः उपसेक इति शब्दस्य अर्थः ज्ञातश्चेत् उपसिक्तम् इत्यस्यापि स एव अर्थः अतः कथयति सेचनेन मृदुकरणम् उपसेकः इति सेचनेन नाम तदेव आर्द्रीकरणेन जलादिना आर्द्रीकरणेन मृदूकरणं यद्भवति तत् उपसिक्तम् अथवा उपसेकः इत्युच्यते कथयति अग्रे व्याख्यात्रा अग्रे अन्यः विचारः कश्चन उच्यमानः वर्तते आदौ वयम् उदाहरणं पश्यामः मूले उच्यते ठक् नाम तदेव औत्सर्गिकः ठक् इत्यर्थः उदाह्रियते दध्ना उपसिक्तं दाधिकम् इति दध्ना उपसिक्तं यद्भवति तद्दाधिकं भवति तर्हि अत्र तदेव दधि इति तृतीयान्तात् अस्मिन् अर्थे उपसिक्तं तेन उपसिक्तम् इत्यस्मिन् अर्थे तदेव ठक् भवति तस्य इकादेशादिकं विधाय उपसिक्तम् इति नैव दाधिकम् इति रूपं यथा पूर्वम् अस्माभिः साधितं संसृष्टे इत्यत्र तद्वद् अत्रापि सिद्ध्यति तत्र व्याख्यात्रा कश्चन विशेषः अस्ति उच्यमानः किं कथयति संसृष्टे इत्येव सिद्धे नियमार्थं सूत्रम् इदं सूत्रं नियमार्थं भवति किं व्यञ्जनवाचिभ्यः उपसिक्ते एव नाम व्यञ्जनवाचिभ्यः शब्देभ्यः उपसिक्तार्थे एव तत्र ठक् प्रत्ययः भवति खलु तेनेह न सूपेन संसृष्टा स्थाली इति स्थाली या भवति सा तु सूपेनापि संसृष्टा भवति खलु
अतः सा तर्हि तत्र स्थाली अपि ठक् प्रत्ययं लभेत, प्राप्नुयात् कदाचित्। अतः स्थाली इति तु व्यञ्जनवाचकः शब्दः नास्ति, अतः तस्मादपि ठक् यथा न स्यात्। नैव सूपेन संसृष्टा स्थाली, आमां सूपशब्दात् तत्र स्थाल्यर्थे, नाम सूपेन संसृष्टा, परन्तु का स्थाली, सूपेन संसृष्टा इति स्थाल्यर्थे सूपशब्दात् ठक् प्रत्ययः न स्यात्, अन्यथा सौपी स्थाली इति अनिष्टं रूपं भविष्यति। कुतः? स्थाली व्यञ्जनं नास्ति खलु। अतः उपसिक्तम् इति यद्यपि संसृष्टे इत्यनेनैव, यथा उपसिक्तं संसृष्ट इत्यनयोः भेदं न भवति इति अयं कथयन् अस्ति व्याख्याता। भाष्ये स्यात् कदाचित् द्रष्टव्यम्। एवं किल। ततः अस्मिन् सूत्रे यद्यपि मूले अयं विचारः न, तथापि व्याख्यात्रा विचारितः, अतः अस्माभिः अत्र चर्चितम्। ततः अग्रिमं सूत्रम् अत्र भवति किम्? ओजस्सहोम्भसा वर्तते इति सूत्रे ओजस्सहोम्भसा इति एकं पदं भवति। तृतीयाविभक्तेः एकवचनं भवति ओजस्सहोम्भस् इति शब्दस्य। वर्तते इति तु क्रियापदं वर्तते। ओजस्सहोम्भसा इत्यस्य विग्रहः द्रष्टव्यः। ओजस् च सहस् च अम्भस् च, अथवा ओजश्च सहश्च अम्भश्च, अम्भश्च सकारान्तः अत्र त्रयः शब्दाः भवन्ति। ओजस् सहस् अम्भस्। सन्धिकार्यवशात् तत्र सूत्रे ओज इत्यनन्तरं विसर्गः श्रूयते, सः इत्यत्र तत्र उत्वं पूर्वरूपादिकं च श्रूयते। सम्यक्। ततः वर्तते इति वृतु वर्तने इति धातोः आत्मनेपदे आत्मनेपदिनः धातोः लट्लकारस्य प्रथमपुरुषस्य एकवचनस्य क्रियापदं भवति इत्यपि वयं जानीमः। प्रकृते विग्रहः कथं? तद् विग्रहः कृतः एव खलु। ओजश्च महश्च अम्भश्च ओजस्सहोम्भस् तेन ओजस्सहोम्भसा समाहारद्वन्द्वः अत्र वर्तते। अतः एकत्वं नपुंसकलिङ्गत्वं च श्रूयमाणं वर्तते। समीचीनम्। ततः तत्र सूत्रम् उच्यते, नाम अत्र किं किम् अनुवर्तते तद् आदौ द्रष्टव्यं। तेन दीव्यति खनति चेति चिदम् इत्यस्मात् तेन, पुनश्च औत्सर्गिकः ठक् अत्र अनुवर्तते, प्रत्ययः परश्च ज्ञाप्रातिपदिकात्, ततश्च समर्थानां प्रथमाद्वा इति एतत् सर्वमपि अत्र लभ्यते। ततः व्याख्यात्रा अत्र अस्ति सूत्रार्थः उच्यमानः। किं कथयति? वर्तते, व्याप्रियते, एवं खलु इत्यर्थे, नाम वर्तते इत्यस्य अर्थस्पष्टतां कुर्वन् इतोपि कथयन् अस्ति। व्याप्रियते, व्याप्रियते नाम व्यवहरति, एकप्रकारकः व्यवहारविशेषः। वर्तते व्याप्रियते इत्यर्थे, वर्तते अर्थात् व्याप्रियते इत्यर्थे ओजस् सहस् अम्भस् एभ्यः, नाम एतत् प्रातिपदिकत्रयात् क्रमशः तत्र तृतीयान्तेभ्यः ठक् स्यात्। नाम एते कीदृशाः? तृतीयान्ताः, अथवा इमानि प्रातिपदिकानि कीदृशानि? तृतीयान्तानि अपेक्षितानि। अतः एभ्यः
ठक् स्यात्, ठक् इति प्रत्ययः औत्सर्गिकः स्यात् इति अर्थः। समीचीनं। तत्र प्रथमम् उदाहरणं प्रस्तूयते। किमुच्यते? औजसिक इति मूले पश्यन्तु। ओजसा वर्तते औजसिकः शूरः इति। ओजः नाम बलं, तदेव कथयति व्याख्याता। ओजसा अर्थात् बलेन वर्तते। औजसिकः शूरः को अर्थः तत्र कृतः इतोपि सरलतया युद्धे व्याप्रियते इत्यर्थः। नाम युद्धे गत्वा तत्र व्यापृतः भवति, युद्धे प्रवृत्तिं करोति, युद्धे व्यवहारं करोति, युद्धं करोति इति सरलः अर्थः। यः सः औजसिकः। तर्हि तत्र ओजसि इति शब्दात् प्रकृते ठक् प्रत्ययः, इकादेशः, आदिवृद्धिः। औजस् इका, औजसिका सुप्रत्ययः सस्य ऋत्वे विसर्गे सति औजसिकः इति रूपं तत्र भवति सिद्धं। सम्यक्। ततः तत्र अग्रे सहसशब्दात् उदाह्रियते। साहसिक इति कथयति? सहसा प्राणवियोग अभ्युपगमेन स्तेये व्याप्रियते इत्यर्थः। सहसा, सहसा अर्थात् अकस्मात् इत्यपि अर्थः भवत्येव खलु। अथवा धैर्यविशेषः, प्रवृत्तिविशेषः। प्राणवियोगाभ्युपगमेन, नाम इदानीम् अभ्युपगमः जातः अर्थात् अवगमनं जातम्। इदानीं तु प्राणवियोगः एव भविष्यति, अन्यथा किमपि कर्तव्यम्, अन्यथा जीवनं न चलिष्यति। स्तेये अर्थात् चौर्यकार्ये व्याप्रियते इत्यर्थः। कस्य? साहसिकः इत्यस्य। नाम चौर्यकार्यस्य तु एकम् उदाहरणं दत्तम्, एवं भिन्नस्थले अपि भवितुम् अर्हति। दुष्टे कर्मणि एव यः प्रवृत्तः भवति, व्यापृतः भवति, स एव साहसिकः इति न। उत्तमेषु कर्मसु अपि यः व्यापृतः भवति सः अपि साहसिकः भवितुम् अर्हति खलु। तत्र मूले तथा उदाहृतं, साहसिकश्चोरः, एवं खलु। तत्र मूलतः सहसि इति शब्दं वयं यदि पश्यामः तर्हि तस्य कोशे कः अर्थः इति तु द्रष्टव्यं स्यात्। आम्, वाचस्पत्यकारः कथयति सहसा इति। सहसा इत्येव अर्थः तेन स्वीकृतः। बलम् इत्यपि अर्थः दृश्यते। अग्रे तृतीयं रूपम् अत्र आम्भसिक इति। तत्र कथं प्रयोगः उक्तः? आम्भसिकः मत्स्यः। कथयति? अम्भसा हेतुना सञ्चारे व्याप्रियते इति। अम्भः नाम जलम् इति भवति खलु। अम्भसा हेतुना सञ्चारे व्याप्रियते इति मूले उक्तं खलु, आम्भसिको मत्स्यः इति। नाम जलेन सह स्वकीयं व्यवहारं करोति, अथवा जले स्वकीयं तरणादिकं करोति, जले विद्यमानाः क्रियाः सम्पादयति स्वकीयाः, तादृशः मत्स्यः आम्भसिकः मत्स्यः भवति। अम्भसा वर्तते, जलेन वर्तते इत्यर्थः आम्भसिकः इत्यस्य रूपस्य भवति। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अद्यतनपाठे तावत् एतावन्तमेव विषयं वयं पठन्तः स्मः। अत्रैव उपसंहरन्तः स्मः। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु
प्राग्वहतीयप्रकरणस्यास्य अथवा ठगधिकारप्रकरणस्यास्य अस्माकं क्रमे पञ्चमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।